मोहरहितसोमसूर्यलोचनं कामदादि दातु दा भक्त कामधेनु श्रीगुरुम् वन्दयामि नारसिंह सरस्वतीश पाहि मां पुण्डरीक आयताक्षकुण्डलेजुतेजसं चण्ड दुरितखण्डनार्थदण्डधारि श्रीगुरुं मण्डलीकमौलितमादण्डभासिताननं वन्दयामि नारसिंहसरस्वतीश पाहि मां वेदशास्त्रसूत्र्यपाद आदिमूर्तिश्रीगुरुम् नादबिन्दुकलातीर्थकल्पपादसेवेयं सेव्यभक्तवृन्दवरद भुय भुयो, भुयो न वन्दयामि नारसेह सरस्वतीश पाहि माम् अष्टयोगतत्त्वनिष्टतुष्टज्ञानं वारिधिं कृष्णवेणीतीरवासपञ्च नदीसङ्गमं कष्टदैन्यदूरभक्ततुष्टकाम्यदायकं वन्दयामि नारसिंह सरस्वतीश पाहि मां नारसिंह सरस्वतीश नाम अष्टमौतिकं हरकृत्य शारदेन गङ्गाधर आत्म ं धारणीक दीक्ष गुरुमूर्ति तोषितं परमात्मानन्दस्य पुत्रपौत्रदायकम् नारिंह सरस्वतीश अष्ट पठे घोर संसार सिंधुताधनम सार्जान दीर्घ आयु आरोग्यादिपम चारुवर्ग काम्य लाभ नि पठे चारुवर्गकाम्यलाभनित्यमेव अवधूतचिन्तन श्रीगुरुदेवदत् श्रीशा श्रीगणेशाय नमः अस्य श्रीरामरक्षा स्तोत्रमन्त्रस्य बुधकौशिक ऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुपछन्दः सीताशक्तिः शक्तिः श्रीमद् हनुमानकीलकम् श्रीरामचन्द्र जपे विनियोगः अत ध्यानम् ध्याये दाजानुबान्धुतशरदनुशं पीतं वासो वसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नम् वामान्कारूढसीतामुखकमलमिलल्लोचनं नीरदाबं। नानालङ्कारदित्तं ददतुमुर्जटा मण्डलं रामचन्द्रम् इति ध्यानं चरितं रघुनाथस्य शतकोटिपविस्तरौ ఏకైకమక్షరం పూసా సా ధ్యాత్వా నాశకం ధ్యానిపలక్ష్యామం రామం రాజీవోచనం జటా ముకుటమండితం సా పాణిన్న పాణిన్నత్తం చరాంతతం విల్లయా జగత్రాతు ఆవిర్భూతం రామరక్షా పఠే ప్రాజ్ఞ పాపగ్ని ప్రాజ్ఞాపర్వకామలా शिरो मे रागम पाला प्रिय श्रुति दशोत्त विश्वाश्रुति मखत्राता मुखम सौमेत्रिवत्सला जिंवा विद्या कंठम भरत वीता स्को दिव्यायुदो पा भुजो भग्नेश कामता कौशी तापदी पात हृदय जामद मध्यन पादसे भवदाशया सुग्रीवेशस्कटी पातु शक्तिनी हनुमत्प्रभु ऊरुग्मत् पातु रक्षत् कुलैनाश् जानुनी सेत कृत्पातु जङ्गे दशमुखान्तर पादो विवेशनश्रेद पातु रामोऽखिलत् प्रभु एता राम पेताम रक्षा या सुकृति पटेत स चिरायु सुखी पुत्रे विजय विनय भवेत् पाताल भूतलव्योमचारिणं छद्मचारिण न दृष्टमतिशक्तास्ते रक्षितं राम रामेति रामभद्रेति रामचंद्रेति वास्मरम नरो न नित्तमे पापे भुक्ति मुक्ति जगज्जेत्र राम नामाद रक्षितं यकंठे धारे तस्य करस्था सर्वसिद्धया वज्रबंतर नामेदं यो राम कवजस्वरेत सर्वत्र लभते जयमंगल आदिष्टवानता स्वप्ने राम रक्षा विनाम्बर तथा लिखितवान् प्रात प्रबुद्धो बुध कौशिका आरामकल्पवृक्षाणां विराम अभिराम अभिरामश्रीलोकानां राम, राम श्रीमान्सनत्प्रभु तरुणो रूपसम्पन्नो पुण्डरीकविशालाक्षो क्षीरकृष्णाजिनाम्बरो फलमूलासिलो दा तापसो ब्रह्मचारीण पुत्रो दशरथ सेतो भातरो रामलक्ष्मण शरण्यो सर्वसत्वाेष्ठ सर्वनुष्यता रक्षकुलतार थ्रायतामो रघुत्तम सज्ज धनुषा विशस्पुशा वक्षणाय सुगण सन्नसिधो रक्षणाय मम रामलक्ष्म वग्रदपति सदैव गच्छता सनद्ध कवचे खड्गे न नि गच्छन्मनोरथोऽस्माकं रामं पातु सलक्ष्मो रामो दाशरथे शूरो लक्ष्मणा नोचरो वरि काकुस्थपुरुष पूर्णकौसल्येयो रघुत्तम वेदान्तवेदयज्ञेश पुराणपुरुषोत्तम जानकेवल्लव श्रीमान् अप्रमेय पराक्रम इत्येदान् मद्भक्तं श्रद्धयाविधा अश्वमेधादिकं पुण्यं सम्प्रात्नो शेन संशया रामं दुर्वादलक्षामं पदमाक्षं पीतवासनम् सुवंतिनादविगण पूर्वज रघुवर सीतापति सुंदर काकुस्थ कुणाक गुण निधिप्र प्रिय धाकेंद्रम सत्यसंधम दशरथ नयनम श्यामल शात मूर्ति वन्दे लोकाभिरामं रघुगलेगं राघवं रावणारि रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीरा वज राम राम, श्री रा... <coughs> गजराम राम। श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गुणामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रबद्धे माता रामो मत्पिता रामचन्द्र स्वामी रामो मत्सगा रामचन्द्र सर्वस्वन्दे रामचन्द्र चंद्रोदया ज्ञान्यंजाने नैव जाने न जाने, जाने। दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुदे यस्य तम वंदे लोकाभिरामं रणरङ्गरीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्दं श्रीरामचन्द्रं शरणं प्रवर्धे मनोजवं मार्ततुल्यवेगम् इतेन्द्रियं बुद्धिमत्तां वरिष्ठं वातात्मजं वा नरयूतमुख्यं श्रीरामदूतं शरणं प्रवर्धे राम रामेते मधुरम मधुराक्ष आवे कविता शाखा वंदे वाल्मीकि कोकिन आपदाम पहरतारम दातारम सर्व लोकाविरामं श्रीरामं विराम श्री राम भूयो भूयो नमाम्य हम भरजनम भोवीजान अर्जनम तर्जनम यमदूतानां रामरामेति गर्जनं रामो राजमणि सदा विजयते रामं रमेशं भजे रामेणावेयतानि शाचर्चमु रामाय तस्मै नमः रामानश्चरायणं वरतरं रामसदा सोष्म्यह रामे चित्तलय सदा भवतु मे भो, भो राम मामोदर राम रामेति रामेति रमे रामे, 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 रामे मनोरमे सहस्रनामि तत्तुल्यम् रामनामवरायणे इति श्रीबुदकौशिकरितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीसीतारामचन्द्रार्पणमस्तु कर्णार्पणमस्तु अवधूतचिन्तनश्रीगुरुदेवदत् मासनं हिमजले स्नानञ्च दिव्याम्बरम् नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जाती चम्पकबिल्वपत्र रचितं पुष्पं च धूपं तथा दीपं देवदयानिदे पशुपते रत्कल्पितं गृह्यतां सौवर्णे नवरत्नखण्डरचिते पात्रे रुतं पायसं भक्ष्यं पञ्चैदं इदं पयोदयुतं रम्बाफलं पाणकं शाखानां रुचिकरं कर्पूरखण्डो ज्वलम् तांबूल मन सा मैया विरीत भक्ता प्रभो स्वीकुर छत्र चादर्शत निर्मल वीणा वेदंगा गीत साष्टांगस्तुतिर्भुतिर्भुविता हेत संकल्पेन समर्पित प्रभु पूजा प्रभो आत्मा तं सहचरा प्राणा शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिसञ्चारप्रदस्तोत्राणि सर्वाणि तु यद्यत् कर्म करोनि तत्तदखिलं शम्भोदवाराकुलं करचरणं वा कायसंशं जं वा श्रवणजय जं मानसं वा मानसंवा सुहातं विहितं विहितं वा समस्व जय जय करुणादे करुणादेश्रीमहादेव शम्भो नमः पार्वतीपते हर हर महादेव रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय सर्वाय महादेवाय ते नमो नमः श्रीवल्लभनरहरि दत्तात्रेयादिगम्बरा यालिनिवासी सद्गुरुसे अरुण काका कृपा का करा श्रीपाद श्रीवल्लभ नर हर दत्तात्रेय यावली निवासी सदगुरुसेव अरुण काका कृपा करा यावली निवासी सदगुरु सेवक का अरुण काका कृपा कर श्रीपाद श्रीवल्लभनरहरि दत्तात्रेयात्रिगम्बरा याव्लिनिवासी सद्गुरुसेवक अरुणकाका कृपाकरा ी नरहरि आनन्द पूर्ण ब्रह्म परमात्मा पुरुषोत्तम सब सन्त जय जय सद्गुरु समर्थ भक्त प्रतिपालक आनन्दवाडी निवासि परम पूज्य सद्गुरु सेवक श्री अरुण काका जय अन्नपूर्णा माता की जय सनातन धर्म की जय भारत माता की, की जय माता की जय तन की जय रक्षा गुरुदेव श्री काका श्री प्रभु भगवान की जय गुरु अन्नपूर्णा माता की जय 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 सतगुरु स्वार्थ अवधूत चिंतन श्री गुरुदेव दत्त जय हो ngay yeah. không